भगवान विष्णु के 108 नाम इस प्रकार है। ओम विष्णुवे नमः, ओम लक्ष्मीपतये नमः, ओम कृष्णाय नमः, ओम वैकुंठाय नमः, ओम गरुड़ध्वजाय नमः, ओम परब्रह्मणे नमः, ओम जगन्नाथाय नमः, ओम वासुदेवाय नमः, ओम त्रिविक्रमाय नमः, ओम दामोदराय नमः, ओम ऋषिकेशाय नमः, ओम पद्मनाभाय नमः, ओम जनार्दनाय नमः, ओम माधवाय नमः, ओम गोविंदाय नमः, ओम केशवाय नमः, ओम नारायणाय नमः, ओम पुरुषोत्तमाय नमः, ओम अधोक्षजाय नमः, ओम अच्युताय नमः, ओम अनंताय नमः, ओम हरये नमः, ओम श्रीधराय नमः, ओम श्रीनिवासाय नमः, ओम श्रीनिधये नमः, ओम श्रीवत्सवक्षसे नमः, ओम श्रीपते नमः, ओम श्रीकांताय नमः, ओम श्रीदाय नमः, ओम श्रीशाय नमः, ओम मधुसूदनाय नमः, ओम चक्रपाण्ये नमः, ओम गदाधराय नमः, ओम शौर्पाण्ये नमः, ओम शंखधारिणे नमः, ओम पीताम्बराय नमः, ओम चतुर्भुजाय नमः, ओम देवकीनंदनाय नमः, ओम यशोदात्मजाय नमः, ओम उपेंद्राय नमः, ओम वामनाय नमः, ओम त्रिविक्रमाय नमः, ओम बलभद्राय नमः, ओम रामाय नमः, ओम राघवाय नमः, ओम रामचंद्राय नमः, ओम सीतापते नमः, ओम रावणाय नमः, ओम परशुरामाय नमः, ओम हयग्रीवाय नमः, ओम नरसिंहाय नमः, ओम वराहाय नमः, ओम कूर्माय नमः, ओम मत्स्याय नमः, ओम बुधाय नमः, ओम कल्किने नमः, ओम सर्वेश्वराय नमः, ओम सर्वज्ञाय नमः, ओम सर्वात्मने नमः, ओम सर्वभूतहितप्रदाय नमः, ओम धर्मगुप्ताय नमः, ओम धर्माध्यक्षाय नमः, ओम सत्याय नमः, ओम सत्यपरायणाय नमः, ओम सत्यव्रताय नमः, ओम सत्यरूपाय नमः, ओम भूर्भव्यभवप्रभवे नमः, ओम आदिदेवाय नमः, ओम देवदेवाय नमः, ओम प्रजापते नमः, ओम हिरण्यगर्भाय नमः, ओम विश्वकर्मणे नमः, ओम विश्वरूपाय नमः, ओम विश्वभराय नमः, ओम विश्वक्सेनाय नमः, ओम जगत्पते नमः, ओम जगदीश्वराय नमः, ओम लोकनाथाय नमः, ओम लोकबंधुवे नमः, ओम लोकसाक्षिणे नमः, ओम चैतन्याय नमः, ओम अचिंत्याय नमः, ओम अव्यक्ताय नमः, ओम निर्गुणाय नमः, ओम सगुणाय नमः, ओम ईश्वराय नमः, ओम परमात्मने नमः, ओम योगेश्वराय नमः, ओम योगिनापते नमः, ओम योगगम्याय नमः, ओम योगविदे नमः, ओम योगिना गुरवे नमः, ओम महायोगिने नमः, ओम महाबलाय नमः, ओम महाबुद्धये नमः, ओम महावीर्याय नमः, ओम महाशक्ते नमः, ओम महादूते नमः, ओम महातेजसे नमः, ओम महादेवाय नमः, ओम महात्मने नमः, ओम महाप्रभवे नमः, ओम परमेश्वराय नमः, ओम नारायणाय नमः, ओम वासुदेवाय नमः, ओम संकर्षणाय नमः, ओम प्रद्युम्नाय नमः, ओम अनिरुद्धाय नमः। ये 108 नाम भगवान विष्णु की महिमा का वर्णन करते हैं और इसे सुनने और जप करने से शांति, समृद्धि और आध्यात्मिक उन्नति प्राप्त होती है। Folded hand.